संस्कृत रसिकेभ्यः कोल्हापुर पंचगंगा नदी समीपम सह्याद्रिराजिभिः सुशोभितं रक्षितं च नगरम् इदम्। अत्र आगन्तुं सर्वे पथाः अतीव सुखदाः। कुतोऽपि आगच्छन्तु। मार्गे हरितानि सस्यपूर्णानि इक्षुक्षेत्राणि नेत्रे सुखयन्ति, मनः अपि आह्लादयन्ति। तथा च गुडशर्करम् अपि वैकुण्ठेन लभ्यते, यत् यात्रायां माधुर्यम् आनयति। स्वागतेन एतेन मनः उत्सुकं भवति नगरं प्रविष्टुम्। नगरं प्रविष्टे सति सम्भ्रमो भवति किल, यत् कुत्र अस्ति भवता गन्तव्यम्। तर्हि प्रष्टव्यं कमपि। अपि दृश्यते सा महिला स्मितवदनेन गुडशर्करायुक्तस्वरेण पृच्छति ननु। कुतूहलं सा अत्र स्वागतम् अपि पूर्णहृदयेन भवति। तस्याः पार्श्वे एव दृश्यते स दृढदेह पुरुषः। वदेत् अपि रंकाळ्याला जायचंय, मग इकडे तिकडे बघू पण नका, सरळ रंकाळा गंतव्यम्। तर्हि अत्र तत्र न द्रष्टव्यमेव, सरलमेव गन्तव्यम् इति श्रुत्वा कस्य दृष्टिः पतेत् तत्र तत्र। अत्र पुरुषाः कीदृशाः? मराठी भाषायामेव शब्दोऽस्ति रांगडा। मराठी भाषा अपि रांगडी। सरलः, स्पष्टः, दृढः, आत्मविश्वासपूर्णः इत्येतेषां गुणानां समवायोऽस्ति एषः शब्दः। किमर्थं न भवेत् तथा? प्रदेशोऽयं रक्षितोऽस्ति एतादृशैः नरसिंहैः।